षोडशावरणम्। ओं पूर्वोक्त एवं गुण विशेषण विशिष्टायां शुभतिथौ श्री परमेश्वर प्रीत्यर्थम् श्री महात्रिपुर सुंदरी समेत श्री रुद्राक्ष रूप महालिंगार्चनांग परमशिव रूप षोडशावरण पूजां करिष्ये। ओं संविन्मय महादेव परामृतरस प्रिया अनुज्ञां देहि मे शंभो षोडशावरणार्चनम्। ओं सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयो जने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे तरिक्षे भवाधि नीलग्रीवाश्च दिकण्ठाश्चर्वा अथः क्षमाचराः नीलग्रीवाश्च दिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनानो ये पथां पथिरक्षय ऐलभृदा यव्युधः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयो जने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृळयन्तु तेयं द्विष्मो यश्च नो द्वेष्टितं वोजम्भे दधामि। ओं नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शृङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीह मामृतात्। ओं श्रीरुद्राक्षरूप महालिङ्ग परमशिवमावाहयामि स्थापयामि पूजयामि अभीष्टसिद्धिं मे देहि शरणागतवत्सल भक्त्या समर्पयेतुभ्यं षोडशावरणार्चनम्। ఈ పూజా విధాన దృశ్యాన్ని కళ్లకు కట్టినట్టుగా చూపించడమే ఈ చిత్రరూప ప్రదర్శన యొక్క ప్రధాన లక్ష్యం. అనుభూతిపూర్వకంగా ఈ సహస్రలింగార్చన పూజా విధానాన్ని ఆచరించి భక్తులందరూ కూడా పరమేశ్వరు యొక్క అనుగ్రహానికి పాత్రులు కావాలని ప్రార్థిస్తున్నాం. ఏతత్ఫలం శ్రీ పరమేశ్వరార్పణమస్తు.